भगवते वासुदेवाय। श्रीशुक उवाच अपश्यताञ्चानिरुद्धं तद्बन्धूनाञ्च भारत। चत्वारो वार्षिका मासा व्यतीजुरनुशोचता। नारदात्तदुपाकर्ण्य वार्तां बद्धस्य कर्म च प्रययुः वृष्णयः कृष्णदेवताः। प्रद्युम्नो युयुधानश्च गदः साम्बोधसारणः। नन्दोपनन्दभद्राद्या रामकृष्णानुवर्तिनः। अक्षौहिणीभिर्द्वादशभिः समेताः सर्वतो दिशम् रुरुधुर्बाणनगरं समन्तात् सात्वतर्षभाः। भज्यमानपुरोद्यानप्राकाराट्टालगोपुरम् प्रेक्षमाणो रुषाविष्टस्तुल्यसैन्योऽभिनिर्ययौ। बाणार्थे भगवान् रुद्रः ससुतैः प्रमथैर्वृतः। आरुह्य नन्द्यवृषभं युयुधे रामकृष्णयोः। आसीत् सुतुमुलं युद्धमद्भुतं रोमहर्षणम्। कृष्णशङ्करयो राजन् प्रद्युम्नगुहयोरपि। कुम्भाण्डकूपकर्णाभ्यां बलेन सह संयुगः। साम्बस्य बाणपुत्रेण बाणेन सह सात्यकेः। ब्रह्मादयः सुराधीशा मुनयः सिद्धचारणाः। गन्धर्वाप्सरसो यक्षा विमानैर्द्रष्टुमागमन्। शङ्करानुचराञ्छौरिर्भूतप्रमथगुह्यकान्। डाकिनीर्यातुधानांश्च वेतालान् सविनायकान्। प्रेतमातृपिशाचांश्च कूष्माण्डान् ब्रह्मराक्षसान्। द्रावयामास तीक्ष्णाग्रैः शरैः शार्ङ्गधनुश्च्युतैः। पृथग्विधानि प्रायुङ्क्तपिनाक्यस्त्राणि शार्ङ्गिणे। प्रत्यस्त्रैः शमयामास शार्ङ्गपाणिरविस्मितः। ब्रह्मास्त्रस्य च ब्रह्मास्त्रं वायव्यस्य च पार्वतम्। आग्नेयस्य च पार्जन्यं नैजं पाशुपतस्य च। मोहयित्वा त्वगिरिसञ्जृम्भणास्त्रेण जृम्भितम्। बाणस्य पृतनां शौरिर्जघानासिगदेषुभिः। स्कन्दः प्रद्युम्नबाणौघैरर्द्यमानः समन्ततः। असृग्विमुञ्चन् गात्रेभ्यः शिखिनापाक्रमद्रणात्। कुम्भाण्डः कूपकर्णश्च पेततुर्मुसलार्दितौ। दुद्रुवुस्तदनेकानि हतनाथानि सर्वतः। विशीर्यमाणं स्वबलं दृष्ट्वा बाणोऽत्यमर्षणः। कृष्णमभ्यद्रवत्सङ्ख्ये रथे हित्वैव सात्यकिम्। धनूंश्याकृष्य युगपद्बाणः पञ्चशतानि वै। एकैकस्मिन् छरौ द्वौ सन्दधेरणदुर्मदः। तानि चिच्छेद भगवान् धनूंषि युगपद्धरिः। सारथिं रथमश्वांश्च हत्वा शङ्खमपूरयत्। तन्माता कोटरानामनग्ना मुक्तशिरोरुहा। पुरोवतस्थे कृष्णस्य पुत्रप्राणरिरक्षया। ततस्तिर्यङ्मुखो नग्नामनिरेक्षन् गदाग्रजः। बाणश्च तावद्विरथश्छिन्नधन्वा विशत्पुरम्। विद्राविते भूतगणे ज्वरस्तु त्रिशिरास्त्रिपात्। अभ्यधावतदाशार्हन् दहन्निव दिशो दश। अथ नारायणो देवस्तन् दृष्ट्वा व्यसृजज्वरम्। माहेश्वरो वैष्णवश्च युयुधाते ज्वरावुभौ। माहेश्वरः समाक्रन्दन् वैष्णवेन बलार्दितः। अलब्ध्वा भयमन्यत्र भीतो माहेश्वरो ज्वरः। शरणार्थी हृषीकेशन्तुष्टावप्रयताञ्जलिः। ज्वर उवाच नमामि त्वानन्तशक्तिं परेशं सर्वात्मानं केवलं ज्ञप्तिमात्रम्। विश्वोत्पत्तिस्थानसंरोधहेतुं यत्तद्ब्रह्म ब्रह्मलिङ्गं प्रशान्तम्। कालो दैवं कर्म जीवस्वभावो द्रव्यं क्षेत्रं प्राण आत्मा विकारः।
तत्सङ्घातो बीजरोह प्रवाहस्त्वन्मायैषा तन्निषेधं प्रपद्ये नानाभावैर्लीलजैवोपपन्नैर्देवान् साधून् लोकसेतोन् बिभर्षि हंस्युन्मार्गान् हिंसया वर्तमानान् जन्मैतत्ते भारहाराय भूमेः तप्तो हन्ते तेजसा दुस्सहेन शान्तोऽग्रेणात्युल्बणेन ज्वरेण तावत्तापो देहिनान्तेऽङ्घ्रिमूलन्नो सेवेरन्यावदाशानुबद्धाः। श्रीभगवानुवाच त्रिशिरस्ते प्रसन्नोऽस्मि व्येतु ते मज्वराद्भयम् यो नो स्मरति संवादं तस्य त्वन्न भवेद्भयम् इत्युक्तोऽच्युतमानम्य गतो माहेश्वरोज्वरः बाणस्तु रथमारूढप्रागाद्योत्स्यञ्जनार्दनम् ततो बाहुसहस्रेण नानायुधधरोऽसुरः मुमोच परमक्रुद्धो बाणांश्चक्रायुधे नृप तस्यास्यतोऽस्त्राण्यसकृच्चक्रेण क्षुरनेमिना चिच्छेद भगवान् बाहून् शाखा इव वनस्पतेः बाहुषु छिद्यमानेषु बाणस्य भगवान् भवः भक्तानुकम्प्युपव्रज्य चक्रायुधमभाषत। श्रीरुद्र उवाच त्वं हि ब्रह्म परं ज्योतिर्गूढं ब्रह्मणि वाङ्मये यं पश्यन्त्यमलात्मान आकाशमिव केवलम् नाभिर्नभोग्निर्मुखमम्बुरेतोऽद्यौ शीर्षमाशाः श्रुतिरङ्घ्रिरुर्वी चन्द्रो मनो यस्य दृगर्क आत्मा अहं समुद्रो जठरं भुजेन्द्रः रोमाणि यस्यौषधयोऽम्बुवाहाः केशाविरिञ्चोधिषणा विसर्गः प्रजापतिर्हृदयं यस्य धर्मः स वै भवान् पुरुषो लोककल्पः तवावतारोऽयमकुण्ठधामन् धर्मस्य गुप्त्यै जगतो भवाय वयं च सर्वे भवतानुभाविता विभावयामो भुवनानि सप्त त्वमेक आद्यः पुरुषो द्वितीयस्तुर्यस्वदृग्हेतुरहेतुरीशः प्रतीयसेथापि यथा विकारं स्वमायया सर्वगुणप्रसिद्ध्यै यथैव सूर्यः पिहितश्छायया स्वया छायाञ्च रूपाणि च सञ्चकास्ति एवं गुणेनापिहितो गुणांस्त्वमात्मप्रदीपो गुणिनश्च भूमन् यन्मायामोहितधियः पुत्रदारगृहादिषु उन्मज्जन्ति निमज्जन्ति प्रसक्ता वृजिनार्णवे देवदत्तमिमं लब्ध्वा नृलोकमजितेन्द्रियः यो नाद्रिये तत्त्वत्पादौ सशोच्यो ह्यात्मवञ्चकः यस्त्वां विसृजते मर्त्य आत्मानं प्रियमीश्वरम् विपर्ययेन्द्रियार्थार्थं विषमत्यमृतं त्यजन् अहं ब्रह्माथ विबुधा मुनयश्चामलाशयाः सर्वात्मना प्रपन्नास्त्वामात्मानं प्रेष्ठमीश्वरम् तन्त्वा जगत्स्थित्युदयान्तहेतुसमं प्रशान्तं सुहृदात्मदैवम् अनन्यमेकं जगदात्मकेतं भवापवर्गाय भजामदेवम् अयं ममेष्टोदजितोऽनुवर्ती ममाभयं दत्तममुष्य देव सम्पाद्यतां तद्भवतः प्रसादो यथा हि ते दैत्यपतौ प्रसादः। श्रीभगवानुवाच यदात्थ भगवंस्त्वन्नः करवामप्रियन्तव भवतो यद्व्यवसितं तन्मे साध्वनुमोदितम् अवध्योऽयं ममाप्येष वैरोचनिसुतोऽसुरः प्रह्लादस्य वरो दत्तो न वध्यो मे तवान्वयः दर्पोपशमनायास्य प्रवृग्ना बाहवो मया सूदितं च बलं भूर्यश्च भाराजितं भुवः चत्वारोऽस्य भुजाः शिष्टा भविष्यन्त्यजरामराः पार्षदमुख्यो भवतो न कुतश्चिद्भयोऽसुरः
इति लब्ध्वा भयं कृष्णं प्रणम्य शिरसासुरः प्राद्युम्निं रथमारोप्य सबद्ध्वा समुपानयत् अक्षौहिण्या परिवृतं सुवासः समलङ्कृतं सपत्नीकं पुरस्कृत्य जयौ रुद्रानुमोदितः स्वराजधानीं समलङ्कृतान् ध्वजैः सतोरणैरुक्षितमार्गचत्वरा विवेशशङ्खानकदुन्दुभिः स्वनैरभ्युद्यतः पौरसुहृद्विजातिभिः य एवं कृष्णविजयं शङ्करेण च संयुगम् संस्मरेत् प्रातरुत्थाय न तस्य स्यात् पराजयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे निरुद्धानयनं नाम 63तमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।